हरि ओम मित्राणि, नमो नमः। सरल संस्कृत शिक्षणस्य नेट JRF परीक्षा सिद्धतायाः अस्मिन् भागे भवतां स्वागतम्। अहमस्मि गणेश हेगडे। वयं साहित्यशास्त्रस्य विषये पठन्तः आस्म। अद्य वयं रसाः के भवन्ति, रसानां स्थायी भावाः के भवन्ति इत्यादि विषयान् पश्यामः। अत्र रस स्थायी भावयोः अत्र तालिका दत्ता अस्ति। रसः शृङ्गारः, शृङ्गाररसस्य स्थायी भावः रतिः भवति। एवं हास्यरसस्य हासः, कर्णरसस्य शोकः, रौद्ररसस्य क्रोधः, एवं वीररसस्य उत्साहः स्थायी भावः भवति। एवं च भयानकरसस्य अत्र भयं स्थायी भावः भवति। वीभत्स रसस्य जुगुप्सा स्थायी भावः, अद्भुतस्य विस्मयः, एवं शान्तस्य शमः। एवं एते नव रसाः भवन्ति, तथैव नव स्थायी भावः भवन्ति। एवं काव्यभेदाः के भवन्ति इति वयं पश्यामः। उत्तमं उत्तमकाव्यं, मध्यमकाव्यं, अधमकाव्यम् इति तत्र त्रिप्रकारकाः काव्यभेदाः भवन्ति। अत्र ध्वनिकाव्यम् उत्तमकाव्यम् इति मन्यते। एवं गुणीभूतव्यङ्ग्यकाव्यं मध्यमकाव्यम् इति मन्यते। एवम् अव्यङ्ग्यम् अथवा चित्रकाव्यम् अत्र अधमकाव्यम् इति मन्यते। संस्कृते दशरूपकाणि भवन्ति, अष्टादश उपरूपकाणि भवन्ति। एवञ्च अग्निपुराणे गद्यकाव्यस्य पञ्चभेदाः स्मृताः। तत्र आख्यायिका, कथा, खण्डकथा, एवं परिकथा, कथानकाः अत्र गद्यकाव्यस्य पञ्चभेदाः भवन्ति। एवम् अग्रे वयं काव्यदोषाः के भवन्ति इति पश्यामः। मित्राणि, इदानीं वयं काव्यदोषान् पश्यामः। अत्र काव्यदोषाः लिखिताः वर्तन्ते। पञ्चदा भवन्ति काव्यदोषाः मम्मटमतेन। एवं पदमात्रगताः दोषाः, एवं पदवाक्यगताः दोषाः, वाक्यमात्रगताः दोषाः, अर्थदोषाः, एवं रसदोषाः काव्यदोषाः भवन्ति मम्मटमतानुसारम्। एवञ्च रसगुणाः त्रयः भवन्ति, माधुर्यम्, ओजः, एवं प्रसादः। माधुर्यम् इत्युक्ते कः अर्थः? तर्हि अत्र लिखितं वर्तते चित्तद्रवीभावमयो आह्लादो माधुर्यम् इत्युच्यते। एवञ्च चित्तस्य विस्ताररूपं दीप्तत्वम् ओजः इत्युच्यते। एवं चित्तं व्याप्नोति यः क्षिप्रं सः प्रसादः इत्युच्यते। एवं वाक्यार्थसम्बन्धे अत्र मीमांसकानां मतं किं वर्तते इति वयम् इदानीं पश्यामः। कुमारीलभट्टस्य अभिहित अन्वयवादः वर्तते। एवं प्रभाकरस्य अन्विताभिधानवादः अत्र प्रसिद्धः वर्तते। तथैव अत्र चतुर्विधा वाक् भवति काव्यशास्त्रे, परा, पश्यन्ति, एवं वैखरी, मध्यमा च इति चतुर्विधा वाक् वर्तते। अत्र व्यक्तिविवेककारः महिमभट्टः उच्यते। महिमभट्टस्य अत्र व्यक्तिविवेककारः इति तस्य अपरं नाम। एवं व्यक्तिविवेकः तस्य कृतिः अपि वर्तते। एवं भर्तृहरिः अत्र व्याकरणशास्त्रे वाक्यपदीयम् इति ग्रन्थं लिखितवान्। एवं तस्य तत्र सः ध्वनिविषये प्रतिपादयति। एवम् अन्येपि बहवः ग्रन्थाः अस्माभिः पूर्वमेव काव्यरक्षणकथनसमये दृष्टाः भवन्ति। एवम् अत्रैव वयं साहित्यशास्त्रस्य स्थूलपरिचयं समापयामः। एवम् अग्रे अन्येन नूतनविषयेण सह वयं पुनर्मिलामः। तावता धन्यवादः।